वल्लीधराय सर्वभवशिवसुब्रह्मण्यमूर्तये नमः ज्ञानशक्तये नमः समस्तोपचारान् समर्पयामि भूर्भुवस्वः श्रीजयसेनाथनाथ सुब्रह्मण्य ज्ञानशक्तये नमः नारिकेलशङ्खानि कदलीफलानि कर्पूरताम्बूलं निवेदयामि कुकीफलसमायुक्तं नागवल्लीधरेर्जनम् कर्पूरलोहयुक्तं ताम्बूलं प्रतिगृह्यताम् कर्पूरताम्बूलं समर्पयामि योगान् पुष्पं वेद पुष्पवान् विरावान् पुष्पवान् भवति चन्द्रमाता अपां पुष्पं पुष्पवान् विरावान् पुष्पवान् भवति यदेवं वेद यो वामागतनं वेद आगतनवान् भवति सुब्रह्मण्याशक्तये नमः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि ॐ निघट्वीरसमायुधीः कालीहरित्वमाभरणीः इन्द्रायाहि सहस्रजुगे अग्निर्बध्नाशिवसनः वाजिश्वेतसगध्रुवः संवत्सरो वटोवर्णैः नित्यास्ते निधरास्तव सुब्रह्मण्यो सुब्रह्मण्यो सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते देवसेना वल्लीधनाथ शरवणभव शिवसुब्रह्मण्यमूर्तये नमः ज्ञानशक्तये नमः शतदीपं दर्शयामि ॐ समर्पिष्य प्रकृतले नस्तजपरस्य महेश्वरः देवसेना वल्लीधनाथ शरवणभव शिवसुब्रह्मण्यमूर्तये नमः ज्ञानशक्तये नमः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि ॐ अग्निमीळे योगीतं यज्ञस्य देवोऽस्ति